श्रीमन्नारायणी दशकं 37 सान्द्रानन्दतनोहरे ननुपुरा दैवासुरे सङ्गरे त्वत्कृता अपि कर्मशेषवशतो एतेन याता गतिम् तेषां भूतलजन्मनां दितिभुवां भारेण दूरार्धिता भूमिः प्राप विरिञ्चमाश्रितपदम् देवैः पुरैवागतैः आहा दुर्जनभूरिभारमथितां पाथो निधौ पातुकाम् एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुरप्रलापविवशाम् आलोक्य धाता महीम् देवानां वदनानि वीक्ष्य परितो दध्यो भवन्तं हरे ऊचे चाम्बुजभूरमूनैसुराः सख्यं धरित्र्या वचः नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे शर्वपुरःसरावयमितो गत्वा पयो वारिधिम् नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनम् ते मुग्धानि वशानि दुग्धजलधेस्तीरं गताः सङ्गताः यावत्पत्पदचिन्तनैकमनसस्तावत् स पाथो जभूः त्वद्वाचं हृदये निशम्य सकलान् आनन्दयन्नूचिवान् आख्यातः परमात्मना स्वयमहम् वाक्यं तदा कर्ण्यताम् जाने दीनदशामहं दिविशदां भूमेश्च भीमैर्नृपैः तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्स्येवार्थमिति त्वदीयवचनम् पाथो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापिता स्वां तेष्वीश गतेषु तावकुकृपा पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्निध्यपुण्योत्तरे धन्यां देवकनन्दनामुदवहत् राजा स शूरात्मजः उद्वाहावसितौ तदीयसहजः कंसोऽथ सम्मानयन् एतौ सूततया गतः पथिरथे व्योमोत्थया त्वद्गिरा अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुमन्तिकगताम् तन्वीं कृपाणीमधात् गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत्त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरम् यूयं नन्वसुराश्च यदवो जानासि किं न प्रभो मायावी स हरिर्भवद्वधकृते भावी सुरप्रार्थनात् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनूनहन् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनूनहन् प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधव रोहिणी त्वमपि भोः सच्चित् सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः सत्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे।